नमः सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य षष्ठः पाठः। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके आहत्य 8 प्रकरणानि वर्तन्ते। चतुर्णां प्रकरणानाम् अध्ययनं समाप्तम्। अवशिष्टेषु प्रकरणेषु विद्यमानं महत्तमं प्रकरणं सुबन्तविचारः। अस्य अध्ययनम् अद्य प्रारभ्यते। तत्र अस्मिन् प्रकरणे आहत्य 23 पाठाः सन्ति। सर्वेपि सरलाः पाठाः, क्लिष्टं किमपि नास्ति। प्रारभामहे। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः सप्तमः पाठः नियतलिङ्गशब्दाः तथा च विशेष्यनिघ्नशब्दाः एतेषां विषये किञ्चित् विस्तरेण स्पष्टीकरोति। तत्र नियतलिङ्गाः शब्दाः इत्युक्ते किम् इति चेत् येषां शब्दानां लिङ्गं निश्चितम् अस्ति, लिङ्गे परिवर्तनं सामान्यरूपेण न भवति, ते नियतलिङ्गाः शब्दाः इति पूर्वस्मिन् वर्गे अस्माभिः दृष्टम्। तत्र सामान्यरूपेण शब्दानां लिङ्गं कथं ज्ञातव्यम् इति संस्कृतस्य प्रारम्भिकस्तरीयैः छात्रैः बहुवारं कृतः प्रश्नः। सामान्यरूपेण लोकात् अन्ये जनाः कथं तस्य शब्दस्य प्रयोगं कुर्वन्ति इति ज्ञात्वा लिङ्गं ज्ञातव्यम् इति तत्र सामान्यम् उत्तरम्। अस्मिन् सन्दर्भे केषाञ्चन शब्दानां लिङ्गनिर्णयस्य विषये छात्रैः कश्चित् क्लेशः अनुभूयते। अतः तादृशानां शब्दानां लिङ्गस्य निर्देशः अत्र अस्मिन् पाठे आदौ कृतः वर्तते। झटिति पश्यामः। सन्धिः इति शब्दः नित्यं पुल्लिङ्गे प्रयुज्यते। सामान्यरूपेण प्रान्तीयभाषासु स्त्रीलिङ्गे अस्य शब्दस्य प्रयोगः कृतः दृश्यते। संस्कृते सन्धिः इति शब्दः पुल्लिङ्गे अस्ति। अयं वृद्धिसन्धिः। ध्वनिः इति शब्दः पुल्लिङ्गे अस्ति। अयं ध्वनिः। सरोवरः लेक् इति शब्दः पुल्लिङ्गे अस्ति। अयं सरोवरः अकारान्तपुल्लिङ्गः शब्दः। व्यक्तिः पर्सन् इति शब्दः संस्कृते स्त्रीलिङ्गे प्रयुज्यते। रामः नाम काचित् व्यक्तिः, नाट् कश्चित् व्यक्तिः। बन्दिः प्रिजनर्, नो चेत् बन्दी इति अपि अस्ति। बन्दिः नो चेत् बन्दी इति शब्दः नित्यं स्त्रीलिङ्गे प्रयुज्यते। देवदत्तः नाम काचित् बन्दिः और काचित् बन्दी इति भवति। संख्यावाचकाः शब्दाः 20, 30, 40 इत्येताः 90 इति पर्यन्ताः स्त्रीलिङ्गे प्रयुज्यन्ते। इयं साधूनां 20 इति वदामः। मित्र इति शब्दः सूर्यः इत्यस्मिन् अर्थे पुल्लिङ्गे अस्ति। सुहृद् फ्रेंड इत्यस्मिन् अर्थे नपुंसकलिङ्गे अस्ति। रामः मम मित्रम् इति वक्तव्यम्। वाहनं व्हीकल इति शब्दः नपुंसकलिङ्गे अस्ति। गणेशस्य वाहनं मूषकः इति उच्यते, न हि गणेशस्य वाहनः मूषकः। अनेन प्रकारेण केषाञ्चन शब्दानां लिङ्गस्य विषये अत्र पाठे आदौ स्पष्टरूपेण उक्तमस्ति। एते सर्वेपि शब्दाः नियतलिङ्गाः, एतेषां लिङ्गं निश्चितमस्ति। तत्र द्वितीयः भेदः विशेष्यनिघ्नशब्दाः। ते शब्दाः येषां लिङ्गं निश्चितं नास्ति अपितु विशेष्यस्य अधीनं, ते विशेष्यनिघ्नशब्दाः। तत्र विशेष्यनिघ्न इत्यस्य पदस्य कः अर्थः इति चेत् यत्
आश्रयं स्वीकरोति, the one which depends on the others, तस्य निघ्नः इति नाम्ना निर्देशः क्रियते। निघ्नः इत्युक्ते अधीनः, डिपेंडेंट ऑन द अदर्स। सो विशेष्यस्य निघ्नः विशेष्यनिघ्नः इति उच्यते। अतः विशेष्यनिघ्नशब्दाः तेषां लिङ्गं निश्चितं नास्ति। निश्चितं नास्ति इत्युक्ते त्रिषु अपि लिङ्गेषु तेषां प्रयोगः भवितुम् अर्हति। कानिचन उदाहरणानि: एक, द्वि, त्रि इत्यादयः शब्दाः एकः बालकः, एका बालिका, एकं फलं, त्रिषु अपि लिङ्गेषु एतेषां प्रयोगः दृश्यते। एते सर्वे विशेष्यनिघ्नशब्दाः। बहवः प्रत्ययान्तशब्दाः अपि विशेष्यनिघ्नाः सन्ति। क्तान्ताः, क्तवतु प्रत्ययान्ताः, तव्यत्, अनीयर्, य, शत्रु, शानच् इत्येते बहवः प्रत्ययाः येषाम् अन्ते विद्यन्ते, ते शब्दाः अपि विशेष्यनिघ्नाः सन्ति। बालकः गतः इति वदामः, बालिका गता, फलं पतितं। मतु प्रत्ययस्य उदाहरणं रामः बुद्धिमान्, सीता बुद्धिमती, युगलम् अपेर् बुद्धिमत् इति उदाहरणानि। गुणवाचकाः शब्दाः अपि विशेष्यनिघ्नाः सन्ति। वृक्षः विशालः, नदी विशाला, फलं विशालम्, अपूपः मधुरः, शर्करा मधुरा, फलं मधुरम्। सर्वनामसंज्ञकाः शब्दाः विशेष्यनिघ्नाः सन्ति। एषः बालकः, एषा बालिका, एतत् फलम्। अनेन प्रकारेण विशेष्यनिघ्नशब्दानामपि बहूनि उदाहरणानि भाषायां विद्यन्ते। इदानीं नियतलिङ्गशब्दाः तथा च विशेष्यनिघ्नशब्दाः एतेषां प्रयोगः विशेषणविशेष्यभावस्य विषये तथा च उद्देश्यविधेयभावस्य विषये कथं करणीयः इत्यस्मिन् विषये किञ्चित् पश्यामः। तत्र विशेषणविशेष्यभावस्य विषये अयं श्लोकः सुप्रसिद्धः अस्ति। यद्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तद्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि। विशेषणसंज्ञकाः शब्दाः सामान्यरूपेण विशेष्यनिघ्नाः सन्ति। अतः विशेष्यस्य एव लिङ्गं वचनं च तैः अनुस्रियते। यथा दीर्घः मार्गः, दीर्घा रज्जुः, दीर्घं गमनम् इति उदाहरणानि। परन्तु कुत्रचित् केषुचन स्थलेषु नियतलिङ्गशब्दाः अपि विशेषणरूपेण प्रयुज्यन्ते। यत्र नियतलिङ्गशब्दाः विशेषणरूपेण प्रयुज्यन्ते तत्र तु यद्लिङ्गं यद्वचनम् अयं नियमः नैव प्रयोक्तव्यः। तत्र नियतलिङ्गशब्दानां लिङ्गं सुनिश्चितम्, अतः तस्मिन् लिङ्गे विशेष्यम् अनुसृत्य परिवर्तनं न भवति। यथा मित्रं देवदत्तः, अत्र मित्रम् इति देवदत्तस्य विशेषणं मित्रम् इति नपुंसकलिङ्गे एव प्रयुज्यते। अतः अत्र यद्यपि विशेष्यं पुल्लिङ्गे अस्ति तथापि विशेषणम् अवश्यं नपुंसकलिङ्गे भवेत्। मित्रः देवदत्तः इति प्रयोगः न करणीयः। अनेनैव प्रकारेण विंशतिः फलानि, विंशतिः इति शब्दः स्त्रीलिङ्गे एकवचने एव भवति। अतः यद्यपि अयं शब्दः फलानि इत्यस्य विशेषणरूपेण प्रयुज्यते तथापि अस्य शब्दस्य लिङ्गं वचनं वा फलानि इत्येतं शब्दं नैव अनुसरति। एतादृशं विशेषणविशेष्यभावस्य विषये यत्र शक्यं तत्र यद्लिङ्गं यद्वचनम् अयं नियमः प्रयोक्तव्यः। परन्तु
यत्र तादृशः प्रयोगः नैव शक्यः तत्र इत्युक्ते यत्र नियतलिङ्गशब्दाः विशेषणरूपेण प्रयुज्यन्ते तत्र तु तादृशः एव भिन्नयोः लिङ्गयोः विशेषणस्य विशेष्यस्य च प्रयोगः करणीयः। उद्देश्य विधेय भावस्य विषये किञ्चित् पश्यामः। पूर्वस्मिन् वर्गे उद्देश्य विधेय भावस्य अध्ययन समये अस्माभिः इदं दृष्टम्। उद्देश्य विधेय भावे सामान्य रूपेण विधेयस्य लिङ्गं वचनं वा उद्देश्यस्य लिङ्गं वचनं वा समानमेव भवेत् इति नावश्यकम्। तत्रापि द्वितीयः अंशः अवश्यम् अस्ति। उद्देश्य विधेय भावे यत्र शक्यं तत्र विधेयं तथा उद्देश्यम् एतयोः लिङ्गं वचनम् अवश्यं समानं स्यात्। इत्युक्ते यदि विशेष्यनिघ्नः शब्दः विधेयरूपेण प्रयुज्यते तत्र तत् विधेयम् उद्देश्यस्य लिङ्गं वचनं च अवश्यम् अनुसरति। यथा आगतवत् इति क्तवतु प्रत्ययान्तः शब्दः विशेष्यनिघ्नः अस्ति, अतः मित्रम् इत्यस्य विधेयरूपेण यत्र सः प्रयुज्यते तत्र अवश्यं सः तस्मिन् एव लिङ्गे भवितुम् अर्हति यस्मिन् लिङ्गे मित्रम् इति शब्दः अस्ति। अतः मित्रम् आगतवत् इति वक्तव्यम्, मित्रम् आगतवान् इति साधु नास्ति। परन्तु मित्रं देवदत्तः आगतवान् इति प्रयोगः उचितः। किमर्थम्? अत्र मित्रं देवदत्तः आगतवान् इत्यस्मिन् वाक्ये आगतवान् इति देवदत्तः इत्यस्य विधेयम् अस्ति। मित्रम् इति शब्दः अत्र केवलं विशेषणरूपेण प्रयुज्यते, तस्य अस्मिन् वाक्ये मुख्यं स्थानं नास्ति। मुख्यं कर्तृत्वं तु देवदत्तस्य। अस्य देवदत्तस्य विधेयरूपेण आगतवान् इति शब्दः प्रयुज्यते। अयम् आगतवान् इति शब्दः देवदत्त इत्यनेन सह अन्वेति इति आशयः। अतः अत्र आगतवान् इति शब्दः इति विधेयं देवदत्तः इति सदृशं पुल्लिङ्गे प्रयुज्यते। अनेनैव प्रकारेण व्यक्तिः इति नित्यस्त्रीलिङ्गः शब्दः, अतः व्यक्तिः गतवती इति वक्तव्यम्। गतवती इति विशेष्यनिघ्नं विधेयम्, अतः तत् व्यक्तिः इति उद्देश्यस्य लिङ्गम् अनुसरति। व्यक्तिः गतवान् इति असाधु। एवमेव रामः नाम व्यक्तिः गतवती इति वक्तव्यम्। किमर्थमिति चेत् अत्रापि गतवती इत्यस्य अन्वयः रामः इत्यनेन सह नास्ति, अपि तु व्यक्तिः इत्यनेन सह अस्ति। विधेयस्य अन्वयः इत्युक्ते साक्षात् सम्बन्धः केन शब्देन सह अस्ति इति दृष्ट्वा तत्र तादृशं लिङ्गं तत्र स्थापनीयं, प्रयोक्तव्यम्। अतः रामः नाम व्यक्तिः गतवान् इति न वक्तव्यं, परन्तु तत्र पदानां क्रमे परिवर्तनं क्रियते चेत् व्यक्तिः रामः गतवान् इति साधु। किमर्थमिति चेत् इदानीं गतवान् इति शब्दः रामः इत्यस्य विधेयरूपेण प्रयुज्यते, रामः इत्यनेन सह अन्वेति। अतः रामः इति सदृशम् एव गतवान् इत्यत्रापि पुल्लिङ्गस्य प्रयोगः क्रियते। अनेनैव प्रकारेण देवदत्तः नाम काचित् बन्दिः पलायितवती। बन्दिः इति स्त्रीलिङ्गे, अतः पलायितवती इति अपि स्त्रीलिङ्गे। परिवर्तनं कुर्मश्चेत् बन्दिः देवदत्तः इति वदामश्चेत् पलायितवान् इति साधुत्वं प्राप्नोति। अत्र अस्मिन् पाठे अग्रे विद्यमानः अन्तिमः विषयः नियतिलिङ्गशब्दानां समासे कथं प्रयोगः भवति इत्यस्मिन् विषये किञ्चित् विवृणोति। तत्र
नियतलिङ्गः शब्दः तत्पुरुषसमासस्य अथवा द्वन्द्वसमासस्य उत्तररूपेण यदा प्रयुज्यते तदा समस्तपदस्य लिङ्गम् अपि नियतलिङ्गसदृशम् एव भवति. If a niyatalinga word is used as the second term inside a tatpurusha samasa or a dvandva samasa, then the entire samasta pada, the linga of that matches the linga of this uttara pada. सीतायाः मित्रं देवदत्तः इत्यत्र सीतायाः मित्रम् इत्यत्र समासः क्रियते. अयं तत्पुरुषः समासः, अतः अत्र सीतामित्र इति शब्दः मित्रसदृशः एव नपुंसकलिङ्गे प्रयुज्यते. सीतामित्रं देवदत्तः इति वदामः. संशयस्य आस्पदं विषयः. आस्पदम् इत्युक्ते अबॉर्ड, स्थानम्. संशयस्य आस्पदं विषयः. अत्रापि षष्ठी तत्पुरुषसमासः भवति. संशयास्पदं विषयः इति वदामः. उभयत्र देवदत्तः इति शब्दः नो चेत् विषयः इति शब्दः पुल्लिङ्गे अस्ति. तस्य विशेषणरूपेण प्रयुक्तौ सीतामित्र तथा संशयास्पद इति शब्दौ तु नपुंसकलिङ्गे एव भवतः. किमर्थमिति चेत् तत्र विद्यमानम् उत्तरपदं नपुंसके अस्ति. अनेनैव प्रकारेण नदः च सरोवरः च नदसरोवरौ. सरोवर इति शब्दः पुल्लिङ्गे, अतः नदसरोवर इति समस्तपदम् अपि अवश्यं पुल्लिङ्गे भवति. एतत् कस्य समासस्य विषये? तत्पुरुषसमासस्य विषये, द्वन्द्वसमासस्य च विषये. तृतीयः समासः अव्ययीभावः. तत्र तु अव्ययस्य निर्माणं भवति, अतः लिङ्गस्य चिन्तनं नावश्यकम्. चतुर्थः अवशिष्टः समासः बहुव्रीहि समासः. बहुव्रीहि समासस्य प्रयोगेण तु नित्यं विशेष्यनिघ्नाः शब्दाः एव सिद्ध्यन्ति. पीतम् अम्बरं यस्य सः. पीतम् इति शब्दः नपुंसकलिङ्गे, अम्बरम् इति शब्दः नपुंसकलिङ्गे, परन्तु तत्र बहुव्रीहि समासेन सिद्धः पीताम्बरः इति शब्दः विष्णोः विशेषणरूपेण प्रयुज्यते चेत् पुल्लिङ्गे, लक्ष्म्याः विशेषणरूपेण प्रयुज्यते चेत् स्त्रीलिङ्गे, मित्रस्य विशेषणरूपेण प्रयुज्यते चेत् पीताम्बरं मित्रम् इति अपि भवितुम् अर्हति. अनेनैव प्रकारेण लब्धम् आस्पदं येन सह, the one who has obtained a place in say Rajya Sabha or assembly. लब्धम् आस्पदं येन सह लब्धास्पदः विद्वान्, लब्धास्पदा विदुषी, लब्धास्पदं मित्रम्. अनेन प्रकारेण बहुव्रीहि समासे विशेष्यनिघ्नस्य निर्माणं भवति. तत्पुरुषसमासे द्वन्द्वसमासे वा उत्तरपदस्य लिङ्गं दृष्ट्वा लिङ्गस्य निर्णयः क्रियते. एतादृशम् अस्मिन् पाठे नियतलिङ्गशब्दाः तथा च विशेष्यनिघ्नशब्दाः एतयोः विषये विस्तरेण उक्त्वा विशेषणविशेष्यभावे, उद्देश्यविधेयभावे तथा च समस्तपदनिर्माणे कथं लिङ्गनिर्णयः भवति इत्यस्मिन् विषये चर्चा कृता वर्तते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः सप्तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः अष्टमः पाठः मात्र, मात्रा इति द्वौ शब्दौ तथा च तादृशः एव श्रूयमाणः मात्रच् इति कश्चन तद्धितप्रत्ययः एतेषां सर्वेषां विषये किञ्चित् विवृणोति. So we are going to learn three different entities.
the matra masculine word, matra the feminine word, and a similar looking tadhita pratyaya called matrach. तत्र आदौ मात्र इति शब्दस्य विषये पश्यामः. मात्र इति शब्दः नियतलिङ्गः अस्ति, नपुंसकलिङ्गे एव प्रयुज्यते. सो मात्रम् इति प्रयोगः भवति. सामान्यरूपेण अयं शब्दः समासे प्रयुक्तः दृश्यते. You don't see matram as a standalone word used in the language. सामान्यरूपेण समासे प्रयोगः भवति. समासे अस्य द्वौ अर्थौ भवितुम् अर्हतः. तत्र अमरकोशे उच्यते मात्रं कार्त्स्न्ये अवधारणे च. कार्त्स्न्यम् इत्युक्ते साकल्यम्, entirely. By the way, this is one of the words in Sanskrit with many vyanjanas together. So ra, ta, sa, na and ya, 5 vyanjanas are connected together. So typically when you want to test whether somebody can write Devanagari properly, this is one of the toughest words that you can give to them. Kartsnyam इत्यत्र पंच व्यंजनानि क्रमेण सन्ति. सो कार्त्स्न्यम् इति शब्दः, साकल्यम् इति तस्य अर्थः, सम्पूर्णरूपेण एंटायरली इति अर्थः. किमुदाहरणं? प्राणिमात्रम् इति उदाहरणं. सर्वेपि प्राणिनः इत्युक्ते प्राणिमात्रम्. सो वाक्ये प्रयोगः देवदत्तः प्राणिमात्रं न हिनस्ति. Devadatta does not kill any of the animals. Means what? All of the animals are safe from Devadatta. Devadattaha pranimatram na hinasti. Evameva manushyamatram means sarvepi manushyaha. Matram iti shabdaha atra kartsnyam sakalyam ityasmin arthe prayujyate. Iti matram shabdasya prathamaha arthaha. द्वितीयः अर्थः अवधारणे इति उच्यते. अवधारणम मीन्स तदेव न अन्यत्. That only, nothing else is called avadharanam. यथा क्षणमात्रम, only for that moment, not more. एकमात्रम, only one, not more. अत्रापि वाक्ये नपुंसकलिङ्गे एव प्रयोगः. महाराजस्य एकमात्रं पुत्री सीता. The only daughter is Sita, not एकमात्रा or एकमात्री पुत्री सीता. अनेन प्रकारेण मात्रम् इति शब्दः साकल्यम् इत्युक्ते कार्त्स्न्यं, नो चेत् तदेव अवधारणम् इत्यस्मिन् अर्थे प्रयुज्यते. कुत्रचित् मात्र इति शब्दः बहुव्रीहि समासे अपि प्रयुक्तः दृश्यते. तत्क्षणे, तस्मिन्नेव क्षणे, in that moment इत्यस्मिन् अर्थे मात्र इति शब्दः यत्र बहुव्रीहि समासे प्रयुक्तः दृश्यते तत्र तु यथा पूर्वस्मिन् पाठे दृष्टं समस्तपदं विशेष्यस्यैव लिङ्गम् अनुसरति. यथा रघुवंशे अयं प्रयोगः दृश्यते असौ गतमात्रः, gone in that instant. असौ गतमात्रः. So understand this. अत्र साकल्यम् इति अर्थः नास्ति, अवधारणम् इति अपि अर्थः नास्ति. कश्चन तृतीयः अर्थः in that moment, तत्क्षणे इति अर्थः अस्ति. अत्र बहुव्रीहि समासः प्रयुज्यते. सो गतमात्रः मनुष्यः, गतमात्रा देवी, गतमात्रं मित्रम्. अनेन प्रकारेण अत्र बहुव्रीहि समासे प्रयोगः भवति चेत् त्रिषु अपि लिङ्गेषु अस्य शब्दस्य प्रयोगः कृतः दृश्यते. एतत् सर्वं मात्र इति शब्दस्य विषये अस्ति. इदानीं द्वितीयः शब्दः मात्रा इति शब्दः. This is a different word.
Similar looking word, that's why it has been collected in the same lesson, but completely different word. Kim nama matra? वर्णस्य उच्चारणार्थम आवश्यकः कालः मात्रा इति नाम्ना ज्ञायते. Matra is a grammar specific term. When the letters are being pronounced, the time required for pronouncing a particular letter, specifically a Hraswa letter, is called matra. So Hraswa swarasya uchcharana kalaha eka matra iti uchyate. So when you pronounce a Hraswa swara like E, U, A, R, the amount of time taken for the pronunciation, it varies from person to person, but the variations are minimum. Some milliseconds here and there difference might be there. So that particular time of pronunciation will be called one matra. Ayam nitya strilingaha shabdaha matra iti strilinge prayujyate. ह्रस्वस्वरस्य उच्चारणकालः एका मात्रा, दीर्घस्वरस्य उच्चारणकालः द्वे मात्रे. So the time required for pronouncing a dirgha letter is double that of the hraswa letter. तत्र प्लुतः इति अपि कश्चन स्वरः अस्ति, कैश्चित् प्रायेण ज्ञायेत. तस्य उच्चारणकालः तिस्रः मात्रा. 3 times the time required for the pronunciation of the hraswa swara. व्यञ्जनस्य उच्चारणकालः तु अर्धा मात्रा. The time required to pronounce a vyanjana is half that of the swara. अनेन प्रकारेण मात्रा इति स्त्रीलिंगे विद्यमानः शब्दः वर्णोच्चारणस्य कालः इत्यस्मिन् अर्थे व्याकरणे प्रयुज्यते. मात्रा इति शब्दस्य अन्यः अपि कश्चन अर्थः अस्ति. मात्रा इति शब्दः परिमाणं, some unit of measurement. प्रान्तीयभाषासु अपि अस्मिन् अर्थे प्रयोगः दृश्यते. अस्मिन्नेव अर्थे संस्कृते अपि प्रयोगः कृतः अवश्यम् अस्ति. अत्रापि अस्य नित्यस्त्रीलिङ्गत्वम् एव. अस्याः रज्ज्वाः एकः अङ्गुलः मात्रा. The length of this rope is 1 finger. Asya jalasya hasti matra. The depth of this water is that 1 elephant might get submerged. अनेन प्रकारेण अत्रापि मात्रा इति शब्दः स्त्रीलिङ्गे एव प्रयुक्तः अस्ति. यद्यपि अङ्गुलः इति पुल्लिङ्गे, हस्ती इति पुल्लिङ्गे, तथापि मात्रा इति स्त्रीलिङ्गे अस्ति. पुनरेकवारम् अयम मात्रा इति शब्दः यत्र बहुव्रीहि समासे प्रयुज्यते. सो बहुव्रीहि समासस्य नियमः तु समानः एव. विशेष्यस्य लिङ्गम् अनुसृत्य बहुव्रीहि समस्तपदस्य लिङ्गम् अपि भवति. अतः बहुव्रीहि समासेन तु विशेष्यविघ्नशब्दाः सिद्ध्यन्ति. अतः मात्रा इति शब्दस्य उत्तरपदरूपेण प्रयोगं कृत्वा सिद्धं बहुव्रीहि समस्तपदं विशेष्यनिघ्नमस्ति. एकमात्रः भवेद् ह्रस्वः. ह्रस्वः स्वरः पुल्लिङ्गे अस्ति. तस्य एका मात्रा. अतः एका मात्रा यस्य सः इति बहुव्रीहि समासः यदा क्रियते तदा एकमात्रः ह्रस्वः इति शब्दः सिद्ध्यति. अयं पुल्लिङ्गे प्रयुज्यते. बहुव्रीहि समासेन निर्मितः अयं शब्दः ह्रस्वः इति विशेष्यस्य लिङ्गम् अनुसरति. एकमात्रः भवेद् ह्रस्वः, द्विमात्रः दीर्घः उच्यते, त्रिमात्रः तु प्लुतः ज्ञेयः, व्यञ्जनं तु अर्धमात्रिकम्. तत्र नपुंसकलिङ्गे अस्ति. किं हस्तिमात्रः अंकुशः? अत्रापि हस्ति मात्रा यस्य सः हस्तिमात्रः अंकुशः इति पुल्लिङ्गे प्रयोगः.
अंगुलिमात्रा इयं रज्जुः, अंगुलिः मात्रा अस्याः सा अंगुलिमात्रा रज्जुः। अत्रापि विशेष्यम् अनुसृत्य स्त्रीलिंगे प्रयोगः दृश्यते। अनेन प्रकारेण अत्र मात्रा इति शब्दस्य अर्थः, तस्य पृथग् रूपेण प्रयोगः, तथा च तस्य समासे प्रयोगः इति सर्वं चर्चितम् अस्ति। अस्मिन्नेव पाठे अग्रे विद्यमानः तृतीयः विषयः मात्रच् इति प्रत्ययः। तद्धितप्रकरणे मात्रच् इति कश्चन प्रत्ययः पाठितः अस्ति। तत् प्रमाणम् अस्य, so you take some unit of measurement and you say that is being used as the unit of measurement. tat pramanam asya अस्मिन् अर्थे प्रातिपदिकात् मात्रच् इति कश्चन तद्धित प्रत्ययः विधीयते. So for example, when you want to say angulihi pramanam asya, this is not a bahuvrihi samasa. It looks very similar to Pitam Ambaram Yasya, but this is a completely different context. Angulihi pramanam asya ityatra anguli iti shabdat matrach iti pratyayah bhavati. Anguli plus matrach gives anguli matra as a pratipadikam. When tadhita pratyayas are added, new pratipadhikas are created. Anguli plus matrach becomes anguli matra iti nutanam pratipadikam. Idam pratipadikam vishesha nignam asti. Trishu api lingeshu asya prayogaha drishyate. Angulihi pramanam asya saha anguli matraha ankushaha. Angulihi pramanam asya सा अंगुली मात्री माला. अयं विशेषः प्रयोगः. मात्रच् प्रत्ययान्ताः ये शब्दाः तेभ्यः स्त्रीलिङ्गे नीप इति कश्चन प्रत्ययः भवति. अंगुली मात्रा इति न वक्तव्यम्. लेट्स् गो बैक ऑन द प्रीवियस स्लाइड. अंगुली मात्रा इति शब्दः अत्र साधु अस्ति. अंगुली मात्रा इयं रज्जुः. तत्र मात्रा इति शब्देन बहुव्रीहि समासे कृते अंगुली मात्रा इति अवश्यं सिद्ध्यति. परन्तु मात्रच् इति प्रत्ययस्य विषये तु अंगुली मात्र इति यः शब्दः, तस्मात् नीप् इत्युक्ते ई इति कश्चन भिन्नः प्रत्ययः भवति. अतः अंगुली मात्री माला, a necklace with the length of one finger, अंगुली मात्री माला इति प्रयोगः दृश्यते. अतः अंगुली मात्रा माला इति अपि साधु, अंगुली मात्री माला इति अपि साधु. परन्तु प्रथमे उदाहरणे मात्रा इति स्त्रीलिङ्गः शब्दः बहुव्रीहि समासः. द्वितीये उदाहरणे अंगुली मात्री इत्यत्र तु मात्रच् इति प्रत्ययः. तत्र नीप् इति स्त्रीलिङ्गे द्वितीयः प्रत्ययः. नपुंसकलिङ्गस्य अपि उदाहरणम् अंगुलिः प्रमाणम् अस्य तत् अंगुलिमात्रं फलम्. अनेन प्रकारेण मात्रच् प्रत्ययान्तशब्दाः त्रिषु अपि लिङ्गेषु भवितुम् अर्हन्ति. एते विशेष्यनिघ्नाः शब्दाः सन्ति. एतादृशम् अस्मिन् पाठे मात्र इति नपुंसकलिङ्गशब्दः, मात्रा इति स्त्रीलिङ्गशब्दः, तथा च मात्रच् इति प्रत्ययः इत्येतेषां सर्वेषामपि चिन्तनं कृतम्. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः अष्टमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः नवमः पाठः आस्पद
इति शब्दस्य विषये किञ्चित् प्रतिपादयति। लघुः पाठः, वेरी स्मॉल लेसन। आस्पद स्थानम् इति अर्थः। अयं शब्दः नियतलिङ्गः अस्ति, नित्यं नपुंसके एव प्रयुज्यते। तत्र मेदिनीकोशे अस्य अर्थः अपि दत्तः अस्ति। आस्पदं पदकृत्ययोः। पद इत्युक्ते प्रतिष्ठा, एबोर्ड, रिस्पेक्ट, स्थानम् इति भिन्नाः अस्य शब्दस्य अर्थाः। नित्यं नपुंसकलिङ्गे अस्ति इति ज्ञातव्यम्। अतः अयं विषयः सुखस्य आस्पदम्। This topic is the place of happiness. It gives happiness इति आशयः। अत्र अयं विषयः सुखस्य आस्पदः इति असाधु प्रयोगः। परन्तु बहुव्रीहि समासे तु विशेष्यनिघ्नः। So this rule always applies. Anytime you use a word in a बहुव्रीहि समास, the resultant word is विशेष्यनिघ्न। अतः लब्धम् आस्पदं येन सह लब्धास्पदः ध्रुवः। He obtained a specific place. लब्धास्पदः ध्रुवः इत्यत्र पुल्लिङ्गे प्रयोगः दृश्यते। साहित्ये अपि आस्पदम् इत्यस्य अनेके प्रयोगाः सन्ति। आस्पदं त्वमसि सर्वसम्पदाम्। You are the abode of all the wealth. निधनता सर्वापदाम् आस्पदम्. All the problems arrive when you don't have money. निधनता इति अस्ति, निधनता इति नास्ति। निधनता सर्व आपदाम् आस्पदम्। करिण्यः कारुण्यास्पदम् इति भामिनीविलासे प्रयोगः। कारुण्यस्य आस्पदं करिण्यः, the female elephants, कारुण्यस्य आस्पदम्। अत्र एतेषु सर्वेषु अपि उदाहरणेषु सर्वत्र आस्पदम् इति शब्दः नपुंसकलिङ्गे एव प्रयुक्तः दृश्यते। अनेन प्रकारेण अस्मिन् पाठे आस्पद इति शब्दस्य अर्थः, तस्य केचन प्रयोगाः च दर्शिताः सन्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 9मः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 10मः पाठः वर तथा च तदनुषङ्गेन सरोवर इति द्वयोः शब्दयोः विषये किञ्चित् विवृणोति। क्रमेण पश्यामः। आदौ वर इति शब्दस्य विषये। वर इति शब्दः आशीर्वचनम्, अनुग्रहः अस्मिन् अर्थे प्रान्तीयभाषासु अपि प्रयुज्यते, संस्कृते अपि प्राचुर्येण प्रयुक्तः दृश्यते। आशीर्वचनम्, अनुग्रहः, ब्लेसिंग इत्यस्मिन् अर्थे प्रयुक्तः वर इति शब्दः नित्यं पुल्लिङ्गे अस्ति। यदि देयो वरो मेद्य, वरः देयः इति पुल्लिङ्गे प्रयोगः। यदि देयो वरो मेद्य लोकानां यो हितो भवेत् तन्मे देहि वरं विष्णो। वरम इति द्वितीया एकवचनम्। हे विष्णु, त्वं मे इत्युक्ते मह्यं वरं देहि, पुल्लिङ्गे द्वितीया एकवचनम्। तन्मे देहि वरं विष्णु, तं वक्ष्यामि शृणुष्व मे। अतः ब्लेसिंग्स इत्यस्मिन् अर्थे प्रयुक्तः वर इति शब्दः पुल्लिङ्गे अस्ति। संस्कृते वर इति शब्दः श्रेष्ठः, सुपीरियर इत्यस्मिन् अर्थे अपि प्रयुज्यते। अस्मिन् सन्दर्भे तु अयं शब्दः विशेष्यनिघ्नः अस्ति। When you want to use the word var to indicate superior, श्रेष्ठ, अत्र त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति। परावरा सारभूता परमाद्या सनातनी परमानन्दरूपा च धन्या मान्या च पूजिता। सो परावरा, इयं देवी परा अस्ति,
वरा अस्ति, श्रेष्ठा अस्ति इति आशयः। अतः अत्र स्त्रीलिङ्गे प्रयोगः भवितुम् अर्हति। वर इति शब्दः अत्र विशेष्यनिघ्नः अस्ति। संस्कृते वर इति शब्दस्य तृतीयः अपि कश्चन अर्थः अस्ति। मनाक् प्रियः, अ लिटिल लाइक्ड इत्यस्मिन् अर्थे अपि वर इति शब्दः प्रयुज्यते। So this is a very typical situation when you have two things, both of them you equally dislike, but you are forced to choose one amongst the two. So then the way you analyze is that one is not liked at all and other is slightly liked. In that context, a little liked अस्मिन् सन्दर्भे वर इति शब्दः अपि संस्कृते प्रयुक्तः दृश्यते. So मनाक् means अल्पम, little. प्रिय means liked. So मनाक् प्रियः, a little liked. अस्मिन् अर्थे वर इति शब्दः नपुंसकलिङ्गे अस्ति. केचन पण्डिताः अव्ययरूपेण अपि मनाक् प्रियः अस्मिन् अर्थे वरम् इति शब्दं स्वीकुर्वन्ति. अतः तत्र मेदिनी कोशे द्वौ अपि पक्षौ स्थापितौ स्तः. मनाग् इष्टे वरं क्लीबम्. मनाक् इष्टे, इष्ट is interested, desired, प्रिय. मनाक् is little. So मनाक् इष्टे वरं क्लीबम्. वर इति शब्दः मनाघिष्टः, मनाक् प्रियः अस्मिन् अर्थे नपुंसकलिङ्गे. केचिद् आहुः तदव्ययम्. सो वरम् इत्येव शब्दः केषाञ्चन मतेन नपुंसकलिङ्गे अस्ति. अत्र निर्दिष्टाः त्रयः अपि अर्थाः अमरकोशे उक्ताः वर्तन्ते. देवाद्वृते वरश्रेष्ठे त्रिषु क्लीबं मनाक् प्रिये. ऑब्जर्व द लाइन. देवात् वृते. देवात् वृते इत्युक्ते ब्लेसिंग obtained from the god. That is आशीर्वचनम् इति अर्थः. अतः देवात् वृते इत्यस्मिन् अर्थे वरः इति पुल्लिङ्गे तदेव अस्माभिः दृष्टम्. आशीर्वचनम् इत्यस्मिन् अर्थे वरः इति पुल्लिङ्गे. श्रेष्ठे त्रिषु. श्रेष्ठः इत्यस्मिन् अर्थे विशेषनिघ्नः इत्युक्ते त्रिषु लिङ्गेषु प्रयुज्यते. मनाक् प्रिये, so a little liked अस्मिन् अर्थे क्लीब. क्लीब is नपुंसकलिङ्ग. क्लैब्यं मास्म गमः पार्थ. Don't behave as if you are a नपुंसक. So क्लीब नपुंसके मनाक् प्रिये इत्यस्मिन् अर्थे वर इति शब्दः प्रयुज्यते. अनेन प्रकारेण त्रयः अर्थाः, त्रयः भिन्नाः लिङ्गविशिष्टप्रयोगाः. आशीर्वचनम् अस्मिन् अर्थे पुल्लिङ्गे, श्रेष्ठः अस्मिन् अर्थे त्रिषु लिङ्गेषु, मनाक् प्रियः अस्मिन् अर्थे नपुंसकलिङ्गे. मनाक् प्रियः इत्यस्य किमुदाहरणं? बहु सुप्रसिद्धं सुभाषितं. सर्पदुर्जनयोर्मध्ये वरं सर्पो न दुर्जनः, सर्पो दशति कालेन दुर्जनस्तु पदे पदे. So amongst a snake and a durjana, you hate both of them, but if you really want to choose one of them, you would probably choose a sarpa. Sarpa durjanayoho madhye varam, a little liked, is sarpa. Stay away from durjana as much as possible, because the sarpa might bite you once in a while. Durjana will bite you every moment. Sarpo dashati kalena durjanastu pade pade. अनेन प्रकारेण अस्मिन् पाठे वर इति शब्दः, तस्य त्रयः अर्थाः, उदाहरणानि च उक्तानि सन्ति. तदनन्तरम् अग्रे अस्मिन्नेव पाठे सरोवर इति शब्दस्य व्युत्पत्तिः उक्ता वर्तते. What is व्युत्पत्तिः? A mechanism to derive the word starting with its constituents, say individual entities in the samasa, or a prakriti and a pratyaya,
So basically, how is the word derived? Etymology, that is called vyutpattihi. So sarovara इति शब्दः पुल्लिङ्गे अस्ति इति पूर्वमेव अस्माभिः दृष्टम्. अस्य शब्दस्य व्युत्पत्तिः कथम् इति पृच्छते चेत् केचन पण्डिताः किं वदन्ति? सरस्सु वरः. सरस् इत्युक्ते लेक्. Amongst all the lakes, this is the Shrestha. So Sarassu Varaha, the Shrestha, the superior amongst all the lakes, iti Sarovaraha, iti Saptami Tatpurushena Ayam Shabdaha Siddhyati, iti Kechana Panditaha Vadanti, Parantu Atra Saptami Tatpurusha Samasasya Vidhanartham Paniniना सूत्रमेव दत्तं नास्ति. So you cannot create words on your own like this if it is not backed by the grammar, if it is not backed by Ashtadhyayi. So सरस्सु वरः सरोवरः इति यद्यपि उचितं भासते तथापि तत्र अष्टाध्याय्यां सूत्रं नास्ति. यदि पाणिनिना तादृशं सूत्रं न रचितं तर्हि तादृशी व्युत्पत्तिः नैव दातुं शक्यते. अतः इयं सिद्धिः दोषपूर्णा एव. तर्हि कथं करणीयम् इति चेत् सरहवरं, that lake which is श्रेष्ठ. सो पूर्वं किम् आसीत्? सरस्सुवरः. इदानीं किम् अस्ति? सरहवरं. सरस् इति शब्दः सकारान्त नपुंसकलिङ्गः, अतः वरम् इति शब्दः अपि नपुंसकलिङ्गे प्रयुज्यते. श्रेष्ठम् इत्यस्मिन् अर्थे सः विशेषनिघ्नः अस्ति, अतः अत्र नपुंसकलिङ्गे प्रयुज्यते. सो सरहवरम् इति कर्मधारय समासेन अत्र सिद्धिः सम्भवति. नीलं च तदुत्पलं नीलोत्पलम् इति उदाहरणं. दीर्घा च असौ रज्जुः दीर्घरज्जुः इति द्वितीयम् उदाहरणम्. अनेन प्रकारेण सरहवरं, द लेक् विच इज श्रेष्ठ इत्यस्मिन् अर्थे कर्मधारय समासेन अस्य शब्दस्य सिद्धिः संभवति इति चारुदेव शास्त्रिभिः शब्दापशब्दविवेकः इत्यस्मिन् ग्रन्थे निर्दिष्टमस्ति. So Shabdapashabdavivekah is a phenomenal text by a scholar called Charudeva Shastri. In this book, he enumerates various words and explains what is the correct usage and what is the wrong usage of these words in the language. So this book itself is an amazing book if you want to study it on your own. Maybe it is a little advanced at your stage, but at some point in time you should definitely consider looking and reading this particular book. So अत्र अस्मिन् पुस्तके चारुदेव शास्त्रिभिः किमुक्तमस्ति? If sarasuvaraha is not an acceptable derivation, then let's do sarahavaram, shreshtham saraha iti ashayah. But if you go by this derivation, there is some other problem that comes up. So if you see the examples of Karmadharaya Samasa, Neelam Utpalam, Neelotpalam, the Visheshana which is Neela comes before. Dirgha Rajjuhu, Dirgha Rajjuhu. We don't say Rajju Dirgha, we say Dirgha Rajjuhu. The Visheshana always comes first. So Samanya Rupena यत्र विशेषण विशेष्ययोः मध्ये समासः भवति तत्र सामान्य रूपेण विशेषण पूर्वपद समासः एव भवति. So technically there are two different types. There is a Visheshana Purvapada and there is a Visheshana Uttarapada. But Visheshana Uttarapada is a very, very specific samasa. There are only handful of examples of Visheshana Uttarapada samasa, like Vaiyakarana, Khasuchihi and so on. You should not think about Visheshana Uttarapada samasa as a general candidate of the samasa. So Visheshanasya उपस्थितौ यत्र समासः क्रियते तत्र विशेषण पूर्वपद समासः एव भवति. Now in Sarahavaram, who is the Visheshana?
the Visheshana is Varam. So technically, if you combine Saraha Varam using a Visheshana Purvapada Samasa, it will be Varasaraha. So Vara will come before, Saras will come later on. Ataha etadrisham Visheshana Purvapada Samasena Varasaraha iti bhavet. अस्माभिः किमिष्यते सरोवरः इति इष्यते, not varasarah. So technically this derivation is also not correct. तर्हि तत्र किं करणीयम् इति चेत् तत्र पाणिनिना मयूरव्यंसकादिः इति कश्चन गणः उक्तः अस्ति. So this is a little complex grammar, but because it is mentioned in your text, I will quickly talk about it. So when Panini discusses various samasas, he gives a group of words and he calls this group as Mayura Vyamsakadi because the first member of this group is the word called Mayura Vyamsaka. So essentially it is a group of words. What is the purpose of these words? Te shabdaha ye anyaihi सूत्रैः न सिद्ध्यन्ति ते शब्दाः पंडितानाम् अनुमतिं स्वीकृत्य मयूरव्यंसकादिगणे भवितुम् अर्हन्ति. Some words which are popularly used in the language, but they are not easily derivable by other sutras of the Samasa Prakaranam. If the general scholarly community accepts them, then these words can be put in the Mayura Vyamsakadi Gana. Once a word enters Mayura Vyamsakadi Gana, it is considered valid even if there is no other sutra. Ataha atra saraha varam ityatra vastutaha varasaraha iti bhavet parantu sarovaraha iti drishyate. Tatra acharyaihi kim kritam मयूरव्यंसकादिगणे तस्य निर्देशः कृतः. अतः मयूरव्यंसकादिगणस्य सामर्थ्यात् विशेषणम् अनन्तरम् आगतम्. So once you enumerate a word in the Mayuravyamsakadigana, minor transformations are acceptable. So instead of Varasaraha, you can say Sarovaraha. You can flip the order. That is called Paranipata. The Visheshana goes as a Uttarapada rather than the Purvapada. So we call it Paranipata. Samasasya अध्ययन समये अपि पूर्वनिपातः परनिपातः इति शब्दौ अस्माभिः दृष्टौ. So Paranipata, it goes and sits as an Uttarapada. Who can do this? Not you or me. Only scholars can do it. So as I mentioned, Charudeva Shastri was one of the big grammarians. He was a great scholar of Sanskrit Vyakarana. So he had this authority. He must have seen such prayogas. He must have seen these derived like this. And then he suggested that Saraha Varam ityatra Sarovara iti shabdaha Mayura Vyamsakadi Gane स्थापयितुं शक्यते. But even if we do this, there is another problem that comes. Saraha varam ityatra varam iti napumsakalinge asti. Ayam tatpurusha samasaha, because Visheshana Purvapada Samasa is a tatpurusha samasa. Mayura Vyamsakadihi also lists only tatpurusha samasa words. Tatpurusha samase Uttarapadasya yad lingam tadeva samastapadasya lingam. अतः अत्र उत्तरपदं नपुंसकलिङ्गे अतः अत्र समस्तपदमपि नपुंसकलिङ्गे भवेत्. So we will have सरोवरम instead of सरोवरः. अतः अत्र एतादृशे परनिपाते कृते सरोवरम इति नपुंसकलिङ्गशब्दः सिद्ध्यति. पुल्लिङ्गशब्दः इष्यते. तर्हि किं करणीयम्? पुंसि अयं शब्दः प्रयुज्यते लोकाश्रयत्वात् लिङ्गस्य इति तत्र आचार्यैः निर्देशः कृतः अस्ति. कः अर्थः? The gender of the words is in general decided by the society. Society in the sense not by the elections but by the prayogas in the society. यथा लोके शब्दस्य प्रयोगाः कृताः दृश्यन्ते
तथा तेषां लिंगं सिद्ध्यति ज्ञाप्यते इति आशयः। अतः सरोवर इति शब्दः पुल्लिंगे लोकेश प्रयुक्तः दृश्यते। अतः मयूरव्यंसकादित्वादेव तस्य पुल्लिंगत्वम् अपि सिद्धं भवति। लोकाश्रयत्वात् तस्य समर्थनं भवितुमर्हति इति आशयः। So to be honest, this is kind of a circus. One way or the other, you are trying to make some kind of adjustments, some kind of approximations, and then coming to the final version. But essentially, this kind of circus, this kind of approximation lies at the heart of this etymology. Etymology is the science of derivation. If you go to Bhashapaka 2 and more interestingly Bhashapaka 3, you will see this circus made again and again. So they will take a word which is not easily derivable, which is not easily expressible in form of a prakruti and a pratyaya, or in form of a samasa, and they will try to bend and twist and slightly change the rules and try to use these kind of loopholes. So Mayuravyamsakati is a kind of loophole. If Panini says you can add whatever you want, it is a loophole. So all these kind of loopholes and some gaps in Panini's rules are twisted, turned, bent, and some kind of derivations are actually done. So it is actually a very interesting study when you go to the advanced levels on how such words get derived. A small impression of that or a small taste of that is being shown over here. Sarovara iti shabdah katham tasya siddhihi sambhavati अस्मिन् सन्दर्भे एतत् सर्वम् अत्र अस्मिन् पुस्तके उक्तमस्ति। अन्ते कः निर्णयः इति चेत् सरोवर इति शब्दः पुल्लिङ्गे एव प्रयुज्यते इति अन्ते निर्णयः। So all this circus is just for satisfying grammarians. A person who has no clue about the grammar but still ends up in using the language, doesn't think of any of these things, that person will use the word sarovara in the pullinga. So अस्माकं कार्यमस्ति कथञ्चित् तस्य पुल्लिङ्गत्वं ज्ञापनीयम् इति। अनेन प्रकारेण सरोवर इति शब्दः पुल्लिङ्गे एव प्रयुज्यते इति अत्र आशयः। एतादृशम् अस्मिन् पाठे वर इति शब्दः तथा च सरोवर इति शब्दः इति द्वयोः अपि शब्दयोः अर्थः, तदनन्तरं सरोवर इति शब्दस्य व्युत्पत्तिः इत्यपि स्पष्टीकृतं वर्तते। अत्रैव भाषापातः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 10मः पाठः समाप्तः।